हरि ओम। केन्द्रीय संस्कृत विश्वविद्यालयस्य व्याकरणाचार्य द्वितीयवर्षस्य प्रियः छात्राः इतः पूर्वं व्याकरणशास्त्रीयनिबन्धे व्याकरणाध्ययनस्य प्रयोजनं समासशक्तिश्च इति विषयद्वयं प्रतिपादितम्। अधुना बौद्धार्थविमर्शः इति निबन्धमादाय अध्यापयामि। तत्र शाब्दिकनये स्फोटो द्विविधो भवति, आभ्यन्तरो बाह्यश्चेति। महाभाष्य कैयट वाक्यपदीयादिग्रन्थानाम् अवलोकनेन ज्ञायते। तत्र आभ्यन्तरस्फोट एव मुख्यो वाचकः, बाह्यस्फोटो मुख्यतया जातिव्यक्तिभेदेन द्विविधो भवति। तथैव वाक्यार्थोऽपि द्विविधः, आभ्यन्तरबाह्यभेदात्। तत्र बौद्ध पदार्थ एवाभ्यन्तरः, यथा निर्विभागस्य आभ्यन्तरस्फोटस्य वाचकत्वं, तथैव निर्विभागस्य अन्तरशक्त्यार्थस्यैव वाचकत्वं प्रतिभारूप एव आन्तरशक्यार्थः। प्रतिभा च बुद्धिविषयता निरूपिण्येव। एवं शक्यार्थस्य वाच्यार्थस्य केवलं बुद्धिसत्तया युक्तत्वं सिद्ध्यति। शाब्दिकाः शब्दार्थयोस्तादात्म्यं स्वीकुर्वन्ति। तादात्म्यञ्च तद्भिन्नत्वे सति तद्भेदेन प्रतीयमानत्वमिति भेदाभेदसमन्वितम्। शब्दार्थयोस्तादात्म्यस्वीकारे कम्बुग्रीवादिमते घटपदवाच्यार्थस्य श्रवणवदनकर्मता नैव संभवेत्। न च अर्थविशिष्टे शब्दे लक्षणया निर्वाहः मुख्यवक्त्वेव निर्वाहः संभवे गौणवृत्तिकल्पनायाः अन्यत्वाच्च। तादात्म्यात् एव ओम इत्येकाक्षरब्रह्म व्याहरणमामनुस्मरण इति भगवद्गीतायां वर्णब्रह्मयोरभेद प्रतिपादनं भवति। न च शब्दार्थयोस्तादात्म्यस्वीकारे मधुशब्दोच्चारणे मुखे माधुर्यरसा स्वादापत्तिः, वह्निशब्दोच्चारणे मुखे दाहापत्तिरिति वाच्यं भेदाभेदस्योपपादितत्वात्। वस्तुतः वैयाकरणमते बौद्ध एवार्थः शक्यः। पदमपि स्फोटात्मकं प्रसिद्धं तयोस्तादात्म्यम्। अतएव शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति विकल्पसूत्रं संगच्छते। अर्थात शब्दज्ञानमात्रेणानुपाती बुद्धावनुपतनशीलो वस्तुशून्यः बाह्यार्थरहितः विशेषेण कल्पित इति विकल्पः। बुद्धि परिकल्पित इति तत्वम्। अतएव
एष बन्ध्यासुतो याति ख पुष्पकृतशेखरः कूर्मक्षीरक्षयेष्णातः ससशृङ्गधनुर्धरः इति। अत्र प्रथमं तु बन्ध्यायाः पुत्रस्यैवासम्भवत्वेन क्रियायाम् अन्वयानुपपत्तिः। तत्र आकाशे पुष्पाणां नितराम् असम्भवेन तद्भूषणधारणासम्भवः। ततः कूर्माणां दुग्धस्याभावसम्भवत्वेन तत्र स्नानक्रियायाः अप्यसम्भवः। ततः ससशृङ्गस्यैवाभावेन असम्भवमिति। बाह्यार्थशून्यत्वे कथम् अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकत्वं भवेदिति बुद्धिपरिकल्पित एवार्थमादाय अर्थवत्वात् प्रातिपदिकत्वे स्वादुत्पत्तिसिद्धिर् अन्यथा अर्थवत्वाभावेन प्रातिपदिकत्वाभावात् अनुपत्तौ बन्ध्यासुतादीनां प्रयोग एव न स्यात् इति तत्त्वम्। न च ससशृङ्गमित्यत्र शृङ्गे शशीयत्वभ्रमे इति तार्किकोक्तमतसमीचीनम् इति वाच्यम्। सशब्दवाच्य जन्तुदर्शनरूपबाधे सति ससशृङ्गे नास्तीति वाक्ये ससशृङ्गमित्यस्य प्रातिपदिकत्वानापत्तेः। तदस्यास्त्यस्मिन्निति मतुप इति सूत्रे भाष्ये भगवता पतञ्जलिना उक्तं सत्तायामर्थे प्रत्ययो यथा स्यात् नैतदस्ति प्रयोजनं न सत्ता पदार्थे व्यभिचरति। अर्थात पदार्थः सत्ताया व्यभिचारी न भवति। कश्चिदपि पदार्थः सत्ताया रहितो न भवति। पदार्थमात्रस्य सत्तायाः एव स्वाभाविकार्थत्वात् बौद्धार्थस्वीकारे घटोऽस्ति इत्यस्य प्रयोगानुपपत्तिः। घटः इति कथनेनैव घटस्य सत्तारूपार्थस्य सिद्धत्वात् सत्तापदार्थे व्यभिचरति इति भाष्योक्तेः उक्तार्थानां प्रयोगः इति न्यायाच्च। ननु बौद्धार्थस्वीकार आवश्यक इति चेत् सत्यं तदभावे घटो नास्ति इति प्रयोगानापत्तेः। उपर्युक्त भाष्यानुसारेण घटः इत्यनेनैव घटस्य सत्ता इत्यर्थसिद्धौ तत्त्वसत्तायाः अभावबोधनाय नास्ति प्रयोगस्य वैयर्थ्यापत्तेश्च। तेन घटोऽस्ति घटो नास्ति इत्यादि स्थलेष्वपि बाह्यसत्तायाः अस्तित्वबोधनाय अस्ति इति प्रयोगः बाह्यसत्तायाः अभावबोधनाय च नास्ति इति प्रयोगश्च संगच्छते। आचार्यैः तदस्यास्तस्मिन्निति मतुप इत्यस्मिन् सूत्रे अस्तिग्रहणं बौद्धार्थाङ्गीकारे प्रमाणरूपेण प्रस्तूयते। बौद्धपदार्थस्वीकारे गौः घटः पटः इत्यादीनां प्रथमान्तपदानां न सत्तां पदार्थे व्यभिचरति इति भाष्यत्वात् सत्ता समाविष्टार्थसिद्धौ
तदस्यास्तस्मिन्निति मतुप इति सूत्रे अस्तिग्रहणस्य वैयर्थ्यापत्तेः गोमान् आसीत् इति भूतकालिकवाक्ये गोमान् भविता इति भविष्यत्कालिकवाक्ये च बाह्यसत्तायाः अभावात् शाब्दबोधानापत्तेश्च। अतः तस्यास्तस्मिन्निति मतुप इति सूत्रे अस्तिग्रहणं व्यर्थं सद्ज्ञापयति यद् बुद्धिपरिकल्पितः बौद्धो वा शक्यार्थो भवति। तेन गोमान् आसीत् गोमान् भविता इत्यादि स्थलेष्वपि शाब्दबोधः भवति। एवमेव बौद्धसत्तायां स्थितायामपि बाह्यसत्तायाः अभावद्योतनाय च घटो नास्ति इति वाक्ये नास्ति पदस्य सार्थक्यं सिद्ध्यति। ननु ससस्रिङ्गं नास्ति इति वाक्ये बौद्धार्थस्वीकारेणैव शाब्दबोध इति चेत् सत्यम्। बौद्धार्थानाङ्गीकारदशायां ससस्रिङ्गे बाह्यससस्रिङ्गस्य बाह्यसत्तारूपत्वाभावात् प्रातिपदिकसंज्ञा नापत्तौ स्वाद्युत्पत्तिर्न स्यात्। अर्थवतो हि शब्दस्यैव अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञा स्वाद्युत्पत्ति कार्यं संभवाच्च। बौद्धार्थ स्वीकारे एव ससस्रिङ्गं नास्ति इत्यत्र अभावज्ञाने आहार्य प्रतियोगी ज्ञानं कारणमिति तार्किकैरुक्तम्। अन्यथा बौद्धार्थ स्वीकारे नीलं सरोजं भवत्येव इत्यत्र एव शब्दस्य अन्वयोग व्यवच्छेद रूपार्थस्य अन्वयापत्तिः। कमले नीलत्व योगस्य प्रसिद्धत्वात् अप्रसिद्ध प्रतियोगिका भावस्य तार्किकैरस्वीकाराच्च। यस्याभावः सप्रतियोगी इति तार्किकं मते भवति। यथा घटाभावस्य प्रतियोगी घटः पटाभावस्य प्रतियोगी पटः परन्तु यस्याभावस्य प्रतियोगी अप्रसिद्धः न सः तार्किकैः स्वीक्रियते। ससस्रिङ्गाभावस्य प्रतियोगित्वेन ससस्रिङ्गस्य बहिर्लोप प्रसिद्धत्वात् प्रतियोगी निर्वाहाय बौद्ध ससस्रिङ्गस्य सत्ता तार्किकैरपि स्वीक्रियते। तेन ससस्रिङ्गं नास्ति इत्यत्र ससस्रिङ्गाभावस्य प्रतियोगी बुद्धिस्थं ससस्रिङ्गं भवति यस्य बहिर्देशे नास्तीति शाब्दबोधः संगच्छते। एवं अंकुरो जायते इत्यादि स्थलेष्वपि बौद्धार्थ स्वीकारेणैव शाब्दबोधो लोके प्रसिद्धः। अतो शाब्दिकैः शब्दस्य शक्यार्थरूपेण बौद्धार्थस्य सत्ता स्वीक्रियते। पतंजलिः व्याकरणमहाभाष्ये उपदेशे जनुनासिक इति सूत्रे उद्देश्यलक्ष्यतां कथयति। उपदिष्टो मे गौरिति गुणैः प्रापणमुद्देशः तथा कञ्चिदाह देवदत्तं मे भवानुदिशतु इति स इहस्थः पाटलिपुत्रस्थं देवदत्तमुद्दिशति। अंगदी कुंडली किरीटी व्यूढ़ोरस्को वृत्तबाहु लोहिताक्षस्तुंगनासो
विचित्राभरण ईदृशो देवदत्त इति कथं न भवति। ईदृश शब्दस्य प्रयोगस्तत्रैव दृश्यते यत्र द्वयोः समानवस्तुनोः निर्देशो भवति। अत एवादृश मन्यत किमपि वस्तु नास्ति यस्य देवदत्ते सादृश्यं भवेत् इति। अत एवात्र ईदृश पदं निरर्थकं भवति। न चात्र बौद्धार्थ स्वीकर्तॄणां मते ईदृश पदं निरर्थकमिति। तेषां मते अंगदित्यादि शब्देभ्यो बुद्धौ प्रतिभासितो यो अर्थस्तादृश एव बाह्यदेवदत्त इत्येव वाक्यार्थत्वं संगतेः। अत्र ईदृश शब्देन कुण्डलित्वादिधर्मैः सह प्रतिभिज्ञाविषयत्वमुपलक्ष्यते। अर्थात अंगदी कुंडली इत्यादि शब्दैर्बुद्धौ यो अर्थो भासितो भवति तस्यैव प्रत्यभिज्ञा ईदृश शब्देन भवति। अनेन बौद्धार्थ बाह्यार्थयोर्भेदोऽपि सूचितो भवति। बौद्ध पदार्थस्य स्पष्टं निरूपणं हेतुमति च पंक्ति 20 30 40 50 60 70 80 90 तदस्यास्तस्मिन्निति मतुप इत्यादीनां सूत्राणां पाणिनिना भाष्ये भगवता पतंजलिना अपि च प्रदीपे गय्यटेन सविस्तरं प्रतिपादनं कृतम्। यथा हेतुमति च इति सूत्रे भाष्ये पतंजलिना उक्तम् इह तु कथं वर्तमान कालता कंसं घातयति बलिं बन्धयतीति चिरहते च कंसे चिरबद्धे च बलौ अत्रापि युक्ता कथं। ये तावदेते शोभिका नामैते प्रत्यक्षं कंसं घातयन्ति प्रत्यक्षं च बलिं बन्धयतीति। चित्रेषु कथं चित्रेष्वपि उद्गुरूणां निपतिताश्च प्रहाराः दृश्यन्ते कंसस्य च कृष्णस्य च। ग्रन्थिकेषु कथं चित्रेष्वपि उद्गुरूणां निपतिताश्च प्रहाराः दृश्यन्ते कंसस्य च कृष्णस्य च। ग्रन्थिकेषु कथं यत्र शब्दग्रंथनमात्रं लक्ष्यते तेऽपि हि तेषाम् उत्पत्ति प्रभृत्या विनाशात् तद्बुद्धिर्व्याचक्षाणाः सतो बुद्धिविषयान् प्रकाशयन्तीति। अर्थात यत्र अयं प्रश्नः समुदेति यत् कंसवधमाचष्टे इति विग्रहे घातयति इत्यत्र बलिबन्धमाचष्टे इति विग्रहे बलिं बन्धयति इत्यत्र च वर्तमानकालता कथं भवति। न च पूर्वकाल एव हते कंसे पूर्वकाले एव बद्धे बलौ च कंसं घातयति बलिं बन्धयति इत्यत्र वर्तमानकालत्व असंगतिरिति वाच्यम्। नाटकेषु सौभिकैः अर्थात नाटके कंसकृष्णाद्यभिनेत्रिभिः प्रत्यक्षमेव कंसवध बलिबन्धादि
दर्शनेन चित्रेष्वपि कंसस्य चोद्घूर्ण निपतित तं प्रहार प्रदर्शनेन च तत्र वर्तमानकालत्व प्रतीतेः। अत्र सतो बुद्धिः विषयान् प्रकाशयन्तीति वचनेन बौद्धार्थ स्वीकारे भगवतः पतञ्जलेराचार्यस्य स्पष्ट संकेतः परिलक्ष्यते। विशेषतः बुद्धिविषयान् इत्यत्र सतः इत्यस्य विशेषणत्वेन प्रयुक्तत्वात् पतञ्जलेः आचार्यस्य मतेपि बौद्धार्थः स्वीक्रियत एवेति नास्ति कश्चित् संदेहः। न सत्तां पदार्थो व्यभिचरति इति भाष्यांशं विवेचयोक्तं कैयटेन प्रदीपे। यावद् बुद्ध्या पदार्थो न विषयीकृतः तावत् पदस्य प्रयोगाभावः। तस्मात् बुद्धिसत्ता समाविष्टोऽर्थो विधि निषेध जनादिभिः संबध्यते। वृक्षोऽस्ति वृक्षो नास्ति वृक्षो जायत इति अत्यन्तासक्तोऽपि बहनि ससविषाणादीन् अर्थान् बुद्ध्या विषयीकृत्य ससविषाणादीनर्थान् बुद्ध्या विषयीकृत्य ससविषाणादिप्रयोगः। तस्मात् बुद्ध्यारूढोपचरिता सत्ता शब्दप्रयोगाश्रयत्वात् व्यभिचारेत्यर्थः। सैव तु बुद्धिसत्ता प्रयोक्तृ प्रतिपत्रीणां बहनेः स्यात् तदा वृक्षः इत्यतः सत्तावगमास्तदीयस्य गतार्थत्वात् प्रयोगो न स्यात्। उपचारसत्तायां त्वेते दोषाः नावतरन्ति। बुद्धिसत्ता समाविष्टस्य बहनेः सत्त्वजन प्रतिपादनायास्ति नास्ति जायत इति प्रयोगात्। उपर्युक्त वचनस्य अवलोकनेन स्पष्टं ज्ञायते यद् भाष्यकारस्य पतञ्जलेः आचार्यस्य कैयटस्य च बौद्धार्थ कीदृशो दृढीयान् विश्वासः आसीदिति अनेन स्पष्टो जायते। कैयटस्य तात्पर्यमिदं यत् यावन्न पदार्थस्य बुद्धिविषयत्वं न तावत् पदप्रयोगासम्भवः। बुद्धिसत्ता समाविष्टस्य बौद्धार्थस्यैव विधिनिषेधजननादिभिः सम्बन्धत्वात् बाह्यसत्तायाः अत्यन्ताभावस्थितौ ससशृङ्गादीन् बुद्धावारूढा आरोपिता च सत्तैव शब्दप्रयोगाश्रय इति न कोऽपि दोषः। सैव बुद्धिसत्ता प्रयोक्तृप्रतिपत्रीणां बाह्यरूपेण भासते। अत्रेदं तत्त्वं बाह्यसत्तास्थितौ बाह्यसत्तायाः समानाधिकरणतया बौद्धार्थो भासते। बाह्यसत्तायाः अभावदशायां केवलं बुद्धिसत्तैव बाह्यरूपेण भासते। अतएव घटाभाववति ग्रहेऽपि घटमानयेति वाक्येन घटान्नय प्रवृत्ति दृश्यते। ततो घटाभाव निश्चये सति वस्तुः या ज्ञानस्य
अयथार्थत्वं स्वीक्रियते। एवं प्रकारेण बौद्धार्थ विषये वैयाकरणैः बहु प्रतिपादितं। नैयायिकाः अपि बौद्धार्थ अस्वीकारे बहु प्रतिपादितम् इति सर्वं मया अत्र उपस्थापितम् इत्यलम्। ओम।